इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् धर्मगुप् धर्मकृद्धर्मी तदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। धर्मगुप् इति शब्दे गुपू रक्षणे इति कश्चित् धातुः, तस्य धातोः पिबन्तशब्दः धर्मगुप् धर्मान् गोपायति इति धर्मगुप् इत्येवं विग्रहो वक्तव्यः। धर्माणां रक्षणं करोति, वैदिकस्य लौकिकस्य च धर्मस्य यः भगवान् रक्षणं करोति सः धर्मगुप् इति स्तूयते। धर्मगुपे नमः। तदनन्तरं धर्मकृत् इति धर्ममेव करोति इति धर्मकृत्। रामाद्यवतारेषु धर्मविग्रहः इति भगवान् स्तुतः, तर्हि धर्ममार्गं स्वयं कृत्वा प्रदर्शयति इत्येवं धर्मकृत् इति शब्दः प्रयुज्यते। कृधातोः पिबन्तशब्दः अयं धर्मकृते नमः। तदनन्तरं धर्मी इति शब्दः धृञ्धातोः मन् प्रत्यये धर्मः इति शब्दो भवति। धारयति इति धर्मः, धर्मः अस्य अस्ति इति धर्मी इति इनि प्रत्ययान्तशब्दः धर्मिणे नमः। तदनन्तरं सत् इति शब्दः, सदिति शब्दः ब्रह्मपर्यायतया बहुत्र प्रयुक्तः। वस्तुतो विद्यमानं परमार्थतो विद्यमानम् इत्यर्थः। तदेव सौम्येदमग्र आसीदेकमेवाद्वितीयम् इत्यादि श्रुतिषु सच्छब्दः परमात्मपरतया प्रयुक्तो वर्तते। कालत्रयाबाध्यं स्वरूपम् इत्यर्थः। सदिति शब्दस्य असधातोः शतर् प्रत्यये सदिति शब्दः जायते। तते नमः इति चतुर्थ्यां प्रयोक्तव्यम्। तदनन्तरम् असत् इति शब्दः इदमपि उपनिषत्सु भगवत्परतया प्रयुक्तम्। असदेव सौम्येदमग्र आसीदिति। कथं तर्हि विपरीतमुच्यते इत्युक्ते विपरीतमिति न, नामरूपादि भावेन अनभिव्यक्तम् इत्यर्थे असदिति शब्दः भगवत्परतया श्रुतौ प्रयुक्तः। अथवा सद्भिन्नम् असत् इति अपरं ब्रह्म इत्यर्थेपि असत् शब्दः प्रयुज्यते। न सत् असत् इति नञ् समासः असते नमः इति चतुर्थ्यां प्रयोक्तव्यं। तदनन्तरं क्षरम् इति शब्दः क्षरधातोः अच् प्रत्ययः नाशरहितम् इत्यर्थे अक्षरम् इति शब्दः प्रसिद्धः। अग्रिमं नाम तदेव भवति, तस्य विपरीतं भवति क्षरम् इति। तर्हि नाशयोग्यम् इत्यर्थः। एतत् पदं कथं भगवत्परतया प्रयोक्तुं शक्यते? भगवतः नित्यत्वात् इति शङ्का भवति अस्माकं। तर्हि किं वक्तव्यं समाधानम् इत्युक्ते इदं पदं विनाशयोग्यप्रपञ्चपरमेव भवतु। तर्हि विश्वम् इति शब्दः यथा विश्वतादात्म्यम् आरोप्य भगवति प्रयुज्यते, तद्वदेव सकलक्षरवक्तु वस्तु तादात्म्यम् आरोपितं तादात्म्यम् आदाय क्षरम् इति शब्दः भगवत् स्तुत्यर्थं प्रयुज्यते इति मन्तव्यं। क्षराय नमः इति। अनेनैव अस्य विपरीतम् अक्षरम् इति शब्दोऽपि व्याख्यातो भवति। कूटस्थनित्यस्वरूपं कूटस्थनित्यं ब्रह्म अक्षरम् इत्युच्यते। अक्षराय नमः। एतदनन्तरम् अविज्ञाता इति शब्दः। असौ भगवान् विज्ञाता न भवति, नासौ परमार्थतः विज्ञाता भवति। विज्ञानस्वरूपत्वात् विज्ञाता नाम विज्ञानाश्रयः इत्यर्थः। यद्यपि भगवान् विज्ञाता इति वक्तुं शक्यते, परन्तु व्यावहारिकसत्यं तत्। पारमार्थिकसत्यं किम् इत्युक्ते भगवान् विज्ञाता विज्ञानस्य आश्रयः न भवति, किन्तु स्वयं विज्ञानस्वरूप एव भवति इति कृत्वा तत् पारमार्थिकं मतं मनसि निधाय अविज्ञाता इति शब्दः भगवत् स्तुत्यर्थं प्रयुक्तः। ज्ञाधातोः तृजन्तरूपमिदम्। अनन्तरं नञ् समासं कृत्वा न विज्ञाता अविज्ञाता इति नञ् तत्पुरुषसमासं कृत्वा पदं निष्पद्यते। अविज्ञात्रे नमः इति चतुर्थ्यां प्रयोक्तव्यं। सहस्रांशुः इति तदनन्तरं नाम अंशुशब्दस्य रश्मिः इत्यर्थः। सहस्रम् अंशवः यस्य वर्तते सः सहस्रांशुः। अयं शब्दस्तु वस्तुतः लोके आदित्यपर्यायः
सूर्यस्य पर्यायत्वेन अयं शब्दः प्रसिद्धः। भगवतस्तु आरोपितं सूर्यतादात्म्यम् आदाय सूर्यवाचकशब्देन भगवान् स्तूयते इति वक्तव्यम्। सहस्रांशवे नमः इति। अंशुशब्दस्तु अशधातोः निपातितः अंशुशब्दः सहस्रांशवे नमः इति चतुर्थ्यां प्रयोगः। एतदनन्तरं विधाता इति। विधाता धान्यधातोः तृच् प्रत्ययान्तशब्दः अयं विधाता। वि इति उपसर्गं पूर्वं योजयित्वा विधाता इति शब्दः निष्पादयितुं शक्यते। विधाता इति शब्दः लोके प्रायेण चतुर्मुख ब्रह्मा इत्यर्थे प्रजापतिः इत्यर्थे प्रसिद्धो वर्तते। पूर्ववदेव तत्तादात्म्यं भगवतः आरोप्य भगवानपि विधाता इति स्तूयते। विधातृस्वरूपः विशेषेण धारणं करोति सर्वम् इति पूर्वोक्त एव अर्थः अत्रापि वक्तुं शक्यते। विधाता। तदनन्तरं कृतलक्षणः इति शब्दः। कृतं निष्पन्नं लक्षणं यस्य सः कृतलक्षणः इति विग्रहः। अत्र लक्षणशब्दस्य स्वरूपम् इत्यर्थः। यस्य स्वरूपम् अनादिकालादेव निष्पन्नं वर्तते तस्मिंश्च स्वरूपे अद्यपर्यन्तं कश्चिदपि विकारो नास्ति, तादृशं स्वरूपं भगवतो वर्तते इति कृत्वा तादृशस्वरूपवान् इत्यर्थे कृतलक्षणः इति शब्दः। अथवा कृतानि लक्षणानि समस्तेन शास्त्रेण यस्य सः कृतलक्षणः इति। सर्वाणि शास्त्राणि अन्ततो गत्वा वेदाः भगवतः स्वरूपं निरूपयितुमेव अन्ततो गत्वा प्रवृत्ताः इति स्थितिः। तस्मात् भगवतः लक्षणान्येव अन्ततो गत्वा यया कयाचित् विधया सर्वेषु शास्त्रेषु निरूप्यते, आस्तिकेषु शास्त्रेषु निरूप्यते, भगवत् परेषु स्वरूपपरेषु शास्त्रेषु निरूप्यते। इत्येवं रीत्या भगवान् कृतलक्षणः इति स्तूयते। कृतलक्षणाय नमः इति।